भगवान सर्वकर्ता दयालु सर्वरक्षकः सदैव नाशकः सर्वसंकटानां सदा मम भगवान् कुरुते यद्दिहितार्थमेव तत्सदा प्रारब्धं मे तदिच्छैव स एव तारको मम यतो मां मिलितः साक्षादक्षरपुरुषोत्तमः निश्चयेन तरिष्यामि दुःखजातं हि तद्बलात् शुद्धोपासन भक्तिं हि पोषयितुं च रक्षितुं भक्तिं मन्दिर निर्माण रूपं प्रावर्तयद्धरिः तथैवाज्ञापयामास सेवार्थं हरिणा सह तस्य चोत्तम भक्तस्य तस्यैवाक्षरस्य च मन्दिराणां हि निर्माणं तदाज्ञामनुसृत्य च देव्यानां क्रियते भक्त्या सर्वकल्याणहेतुना स्वामी नारायणः साक्षादक्षराधिपतिर्हरिः परमात्मा परब्रह्म भगवान् पुरुषोत्तमः साक्षात् ब्रह्माक्षरं स्वामी गुणातीतः सनातनं तस्य परम्पराद्यापि ब्रह्माक्षरस्य राजते एक एवेष्ट देवो नः एक एव गुरुस्तथा एकश्चैवापि सिद्धान्त एवं नः एकता सदा सर्वकर्ता च साकार सर्वोपरि सदा हरिः मुमुक्षूणां विमोक्षाय प्रकटो वर्तते सदा ब्रह्माक्षर गुरुद्वारा भगवान् प्रकटः सदा सहितः सकलैश्वर्ये परमानन्दमर्पयन् प्रीतिः कार्यात्मबुद्धिश्च ब्रह्माक्षरे गुरो दृढा प्रत्यक्ष भगवद्भावात् सेव्यो ध्येयः स भक्तितः स्वामी नारायणेनेह सिद्धान्तोऽयं प्रबोधितः गुरुभिश्च गुणातीतैर्दिगन्तेऽयं प्रवर्तितः यज्ञपुरुषदासेन स्थापितो मूर्तिमत्तया गुरुचरित्रग्रन्थेषु पुनरयं दृढायितः प्रमुखगुरुणायोऽयं स्वीयाक्षरैः स्थिरीकृतः साक्षाद्गुरोः प्रसङ्गेन लभ्यतेऽयं हि जीवने स्वदुर्गुणान् अपाकर्तुं सम्प्राप्तुं सद्गुणा सदा सत्सङ्गाश्रयणं कार्यं स्वस्य परममुक्तये प्रसन्नतां समावाप्तुं स्वामिनारायणप्रभोः गुणातीतगुरूणां च सत्सङ्गमाश्रयेत् सदा अहो इहैव न प्राप्ता वक्षरपुरुषोत्तमो तत्प्राप्तिगौरवान् नित्यं सत्सङ्गानन्दमाप्नुयात् कर्तायं सर्वहर्तायं सर्वोपरि नियामकः प्रत्यक्षमिह लब्धो मे स्वामी नारायणो हरिः अत एवास्मि धन्योऽहं परमभाग्यवानहं कृतार्थश्चैव निःशङ्को निश्चिन्तोऽस्मि सदा सुखी एवं प्राप्तेर्महिम्नश्च प्रत्यहं परिचिन्तनं प्रभो प्रसन्नतायाश्च कार्यं स्थिरेण चेतसा